श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे षट्सप्ततितमः सर्गः। प्रवृत्ते संकुले तस्मिन् घोरे वीरजनक्षये अंगदः कंपनं वीरम् आससादरणोत्सुकः। आहूय सोऽङ्गदं कोपात् ताडयामास वेगितः। गदया कंपनः पूर्वं सचचालभृशाहतः। ससंज्ञां प्राप्य तेजस्वी चिक्षेपशिखरं गिरेः। अर्दितश्च प्रहारेण कंपनः पतितो भुवि। ततस्तु कंपनं दृष्ट्वा शोणिताक्षो हतं रणे। रथेनाभ्यपतत् क्षिप्रं तत्राङ्गदमभीतवत्। सोऽङ्गदं निशितैर्बाणैः तदा विव्याथ वेगितः। शरीरधारणैस्तीक्ष्णैः कालाग्निसमविग्रहैः। क्षुरक्षुरप्रैर्नाराचैः वत्सदन्तैः शिलीमुखैः। कर्निशल्यविपाठैश्च बहुभिर्निशितैः शरैः। अंगदः प्रतिविद्धाङ्गः वालिपुत्रः प्रतापवान्। धनुरग्र्यं रथं बाणान् ममर्दतरसा बली। शोणिताक्षस्ततः क्षिप्रम् असिचर्म समाददे। उत्पपात दिवं क्रुद्धः वेगवान् अविचारयन्। तं क्षिप्रतरमाप्लुत्य परामृश्याङ्गदो बली। करेण तस्य तं खड्गं समाच्छिद्य ननाद च। तस्यां सफलके खड्गं निजघान ततोऽङ्गदः। यज्ञोपवीतवच्चैनं चिच्छेदकपिकुञ्जरः। तं प्रगृह्य महाखड्गं विनद्य च पुनः पुनः। वालिपुत्रोऽभिदुद्राव रणशीर्षे परानरीन्। आयसीं तु गदां वीरः प्रगृह्य कनकाङ्गदः। शोणिताक्षः समाविध्य तमेवानुपपातः। प्रजङ्घसहितो वीरः यूपाक्षस्तु ततो बली। रथेनाभिययौ क्रुद्धः वालिपुत्रं महाबलम्। तयोर्मध्ये कपिश्रेष्ठः शोणिताक्षप्रजङ्घयोः। विशाखयोर्मध्यगतः पूर्णचन्द्र इवाभवत्। अंगदं परिरक्षन्तौ मैन्दोद्विविद एव च। तस्य तस्थतुरभ्यासे परस्परदिदृक्षया। अभिपेतुर्महाकायाः प्रतियत्ता महाबलाः। राक्षसा वानरान् रोषात् असिचर्मगदाधराः। त्रयाणां वानरेन्द्राणां त्रिभिः राक्षसपुङ्गवैः। संसक्तानां महद्युद्धम् अभवद्रोमहर्षणम्।
ते तु वृक्षान् समादाय सम्प्रचिक्षिपुराहवे खड्गेन प्रतिचिच्छेद तान् प्रजङ्घो महाबलः रथान् अश्वान् द्रुमैः शैलैः ते प्रचिक्षिपुराहवे शरौघैः प्रतिचिच्छेद तान् यूपाक्षो निशाचरः सृष्टान् द्विविधमैन्दाभ्याम् द्रुमान् उत्पाट्य वीर्यवान् बभञ्ज गदया मध्ये शोणिताक्षः प्रतापवान् उद्यम्य विपुलम् खड्गम् परमर्म निकृन्तनम् प्रजङ्घो वालिपुत्राय अभिदुद्राववेगितः तमभ्याशगतम् दृष्ट्वा वानरेन्द्रो महाबलः आजघानाश्वकर्णेन द्रुमेणातिबलस्तदा बाहुं चास्य सनिस्त्रिंशम् आजघानसमुष्टिना वालिपुत्रस्य घातेन सपपातक्षितावसिः तं दृष्ट्वा पतितं भूमौ खड्गम् उत्पलसन्निभम् मुष्टिं संवर्तयामास वज्रकल्पं महाबलः ललाटे स महावीर्यम् अंगदं वानरर्षभम् आजघान महातेजाः समुहूर्तं चचालः ससंज्ञां प्राप्य तेजस्वी वालिपुत्रः प्रतापवान् प्रजङ्घस्य शिरः कायात् खड्गेनापातयत् क्षितौ सयूपाक्षोऽश्रुपूर्णाक्षः पितृव्ये निहते रणे अवरुह्य रथात् क्षिप्रम् क्षीणेषु खड्गमाददे तमापतन्तं सम्प्रेक्ष्य यूपाक्षम् द्विविधस्त्वरन् आजघानो रसिक्रुद्धः जग्राह च बलात् बली गृहीतं भ्रातरं दृष्ट्वा शोणिताक्षो महाबलः आजघान गदाग्रेण वक्षसि द्विविधं ततः स गदाभिहतस्तेन चचाल च महाबलः उद्यतां च पुनस्तस्य जहारद्विविधो गदाम् एतस्मिन्नन्तरे वीरः मैन्दो वानरयूथपः यूपाक्षं ताडयामास तलेनोरसि वीर्यवान् तौ शोणिताक्षयूपाक्षौ प्लवङ्गाभ्यां तरस्विनौ चक्रतुः समरे तीव्रम् आकर्षोत्पाटनं भृशम् द्विविधः शोणिताक्षन्तु विददारनखैर्मुखे निष्पिपेष च वेगेन क्षितावाविध्य वीर्यवान् यूपाक्षम् अभिसङ्क्रुद्धः मैन्दो वानरयूथपः पीडयामास बाहुभ्यां सपपात हतः क्षितौ हतप्रवीरा व्यथिताः राक्षसेन्द्रचमूस्तदा जगामाभिमुखी सा तु कुम्भकर्णसुतो यतः आपतन्तीं च वेगेन कुम्भस्तां सान्त्वयच्चमूम्
अधोत्कृष्टं महावीर्यैः लब्धलक्ष्यैः प्लवङ्गमैः निपातितमहावीरान् दृष्ट्वा रक्षश्च मूं ततः कुम्भः प्रचक्रे तेजस्वी रणे कर्म सुदुष्करम् स धनुर्धन्विनां श्रेष्ठः प्रगृह्य सुसमाहितः मुमोचासी विषप्रख्यान् शरान् देहविदारणान् तस्य तच्छुशुभे भूयः सशरं धनुरुत्तमं विद्युदैरावतार्चिष्मद्वितीयेन्द्रधनुर्यथा आकर्णाकृष्टमुक्तेन जघानद्विविधं तदा तेन हाटकपुङ्खेन पत्रिणा पत्रवाससा सहसाभिहतस्तेन विप्रमुक्तपदः स्फुरन् निपपाताद्रिकूटाभः विह्वलः प्लवगोत्तमः मैन्दस्तु भ्रातरं दृष्ट्वा भग्नं तत्र महाहवे अभिदुद्राववेगेन प्रगृह्य महतीं शिलाम् तां शिलां तु प्रचिक्षेप राक्षसाय महाबलः बिभेदतां शिलां कुम्भः प्रसन्नैः पञ्चभिः शरैः सन्धाय चान्यं सुमुखं शरम् आसीविषोपमम् आजघानमहातेजाः वक्षसि द्विविधाग्रजम् स तु तेन प्रहारेण मैन्दो वानरयूथपः मर्मण्यभिहतस्तेन पपात भुवि मूर्च्छितः अंगदो मातुलौ दृष्ट्वा पतितौ तु महाबलौ अभिदुद्राववेगेन कुम्भम् उद्यतकार्मुकम् तमापतन्तं विव्याध कुम्भः पञ्चभिरायसैः त्रिभिश्चान्यैः सितैर्बाणैः मातङ्गमिव तोमरैः सोऽङ्गदं विविधैर्बाणैः कुम्भो विव्याधवीर्यवान् अकुण्ठधारैर्निशितैः तीक्ष्णैः कनकभूषणैः अंगदः प्रतिविद्धाङ्गः वालिपुत्रो न कम्पते शिलापादपवर्षाणि तस्य मूर्ध्नि ववर्षः स प्रचिच्छेदतान् सर्वान् बिभेद च पुनः शिलाः कुम्भकर्णात्मजः श्रीमान् वालिपुत्रसमीरितान् आपतन्तं च सम्प्रेक्ष्य कुम्भो वानरयोथपम् भ्रुवोर्विव्याधबाणाभ्याम् उल्काभ्यामिव कुञ्जरम् तस्य शुश्रावरुधिरम् पिहिते चास्य लोचने अंगदः पाणिना नेत्रे पिधाय रुधिरोक्षिते सालमासन्नमेकेन परिजग्राह पाणिना सम्पीड्य चोरसि स्कन्धम् करेणाभिनिवेश्य च किञ्चिदभ्यवनं यैनम् उन्ममाथ यथा गजः तमिन्द्रकेतुप्रतिमं वृक्षं मन्दरसन्निभं समुत्सृजन्तं वेगेन पश्यतां सर्वरक्षसाम्
स बिभेदसितैर्बाणैः सप्तभिः कायभेदनैः अङ्गदो विव्यधे भीक्ष्णं ससाद च मुमोह च अङ्गदं व्यथितं दृष्ट्वा सीदन्तमिव सागरे दुरासदं हरिश्रेष्ठं रामायान्येऽन्यवेदयन् रामस्तु व्यथितं श्रुत्वा वालिपुत्रं रणाजिरे व्यादिदेशहरिश्रेष्ठान् जाम्बवत्प्रमुखांस्ततः ते तु वानरशार्दूलाः श्रुत्वा रामस्य शासनम् अभिपेतुः सुसंक्रुद्धाः कुम्भम् उद्यतकार्मुकम् ततो द्रुमशिलाहस्ताः कोपसंरक्तलोचनाः रिरक्षिषन्तोऽभ्यपतन् अङ्गदं वानरर्षभाः जाम्बवांश्च सुषेणश्च वेगदर्शी च वानरः कुम्भकर्णात्मजं वीरं क्रुद्धाः समभिदुद्रुवुः समीक्ष्यापततस्तांस्तु वानरेन्द्रान् महाबलान् आववारशरौघेण नगेनेव जलाशयम् तस्य बाणपथं प्राप्य न सेकुरतिवर्तितुं वानरेन्द्रा महात्मानः वेलामिव महोदधिः तांस्तु दृष्ट्वा हरिगणान् शरवृष्टिभिरर्दितान् अङ्गदं पृष्ठतः कृत्वा भ्रातृजं प्लवगेश्वरः अभिदुद्राववेगेन सुग्रीवः कुम्भमाहवे शैलसानुचरं नागं वेगवानिव केसरी उत्पाट्य च महाशैलान् अश्वकर्णान् धवान् बहून् अन्यांश्च विविधान् वृक्षान् चिक्षेप च महाबलः तां छादयन्तीम् आकाशं वृक्षवृष्टिं दुरासदां कुम्भकर्णात्मजः शीघ्रं चिच्छेद निशितैः शरैः अभिलक्षेण तीव्रेण कुम्भेन निशितैः शरैः आचितास्ते द्रुमारेजुः यथा घोराः शतघ्नयः द्रुमवर्षन्तु तच्छिन्नं दृष्ट्वा कुम्भेन वीर्यवान् वानराधिपतिः श्रीमान् महासत्त्वो न विव्यथे निर्भिद्यमानः सहसा सहमानश्च तान् शरान् कुम्भस्य धनुराक्षिप्य बभञ्जेन्द्रधनुष्प्रभम् अवप्लुत्य ततः शीघ्रं कृत्वा कर्म सुदुष्करम् अब्रवीत् कुपितः कुम्भं भग्नशृङ्गमिव द्विपम् निकुम्भाग्रजवीर्यन्ते बाणवेगवदद्भुतं सन्नतिश्च प्रभावश्च तव वा रावणस्य वा प्रह्लादबलिवृत्रघ्नकुबेरवरुणोपमा एकस्त्वम् अनुजातोऽसि पितरं बलवृत्ततः त्वामेवैकं महाबाहुं चापहस्तम् अरिन्दमं त्रिदशानातिवर्तन्ते
जितेन्द्रियमिवाधयः विक्रमस्व महाबुद्धे कर्माणि मम पश्यतः वरदानात् पितृव्यस्ते सहते देवदानवान् कुम्भकर्णस्तु वीर्येण सहते च सुरासुरान् धनुषीन्द्रजितस्तुल्यः प्रतापे रावणस्य च त्वमद्य रक्षसां लोके श्रेष्ठोऽसि बलवीर्यतः महाविमर्दं समरे मया सह तवाद्भुतम् अद्य भूतानि पश्यन्तु शक्रशम्बरयोरिव कृतमप्रतिमं कर्म दर्शितं चास्त्रकौशलम् पातिता हरिवीराश्च त्वया वै भीमविक्रमाः उपालम्भभयाच्चापि नासि वीरमया हतः कृतकर्मा परिश्रान्तः विश्रान्तः पश्य मे बलम् तेन सुग्रीववाक्येन सावमानेन मानितः अग्नेराज्याहुतस्येव तेजस्तस्याभ्यवर्धत ततः कुम्भस्तु सुग्रीवं बाहुभ्यां जगृहे तदा गजाविवाहितमदौ निःश्वसन्तौ मुहुर्मुहुः अन्योन्यगात्रग्रथितौ कर्षन्तावितरेतरम् सधूमां मुखतो ज्वालां विसृजन्तौ परिश्रमात् तयोः पादाभिघाताच्च निमग्ना चाभवन्मही व्याघूर्णिततरङ्गश्च चुक्षुभे वरुणालयः ततः कुम्भं समुत्क्षिप्य सुग्रीवो लवणाम्भसि पातयामास वेगेन दर्शयन्नुदधे स्थलम् ततः कुम्भनिपातेन जलराशिः समुत्थितः विन्ध्यमन्दरसङ्काशः विससर्पसमन्ततः ततः कुम्भः समुत्पत्य सुग्रीवम् अभिपत्य च आजघानोरसि क्रुद्धः वज्रवेगेन मुष्टिना तस्य चर्म च पुस्फोट बहुशुश्रावशोणितम् स च मुष्टिर्महावेगः प्रतिजघ्ने स्थिमण्डले तदा वेगेन तत्रासीत् तेजः प्रज्वलितं मुहुः वज्रनिष्पेषसञ्जाता ज्वालामेरौ यथा गिरौ स तत्राभिहतस्तेन सुग्रीवो वानरर्षभः मुष्टिं संवर्तयामास वज्रकल्पं महाबलः अर्चिः सहस्रविकचं रविमण्डलसप्रभं समुष्टिं पातयामास कुम्भस्योरसि वीर्यवान् स तु तेन प्रहारेण विह्वलो भृशताडितः निपपात तदा कुम्भः गतार्चिरिव पावकः मुष्टिनाभिहतस्तेन निपपाताशु राक्षसः लोहिताङ्ग इवाकाशात् दीप्तरश्मिर्यदृच्छया कुम्भस्य पततो रूपं भग्नस्योरसि मुष्टिना
बभौ रुद्राभिपन्नस्य यथा रूपं गवां पतेः तस्मिन् हते भीमपराक्रमेण प्लवङ्गमानां वृषभेण युद्धे महिषशैला सवना च चाला भयं च रक्षांस्यधिकं विवेश। इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 86तमः सर्गः।